श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्याख्यायां मालिकायाम् अद्यतनश्लोकः एवं वर्तते युष्माकं पुरतः। दीपमूले स्थितो ब्रह्मा दीपमध्ये जनार्दनः दीपाग्रे शङ्करः प्रोक्तो दीपज्योतिर्नमोऽस्तु ते। एतस्य श्लोकस्य पदच्छेदः एवं भवेत्। दीपमूले स्थितः ब्रह्मा दीपमध्ये जनार्दनः दीपाग्रे दीपाग्रे शङ्करः प्रोक्तः दीपज्योतिः नमः अस्तु ते। इदानीम् एतस्य श्लोकस्य अन्वयं जानीमः। अत्र अस्ति, पश्यत। दीपमूले ब्रह्मा स्थितः, दीपमध्ये जनार्दनः स्थितः इति स्वीकर्तव्यः। दीपाग्रे शङ्करः प्रोक्तः दीपज्योतिः ते नमः अस्तु। अत्रापि पुनः दीपं प्रज्वाल्य वयं नमस्कारं कुर्मः। हे दीपज्योतिः ते नमः अस्तु इति प्रार्थनां कुर्मः। दीपस्य मूलभागे आरम्भभागे ब्रह्मा सृष्टिकर्ता वर्तते, स्थितः तत्र वर्तते, विद्यते इत्यर्थः। दीपस्य मध्यभागे जनार्दनः विष्णुः नारायणः स्थितः वर्तते। दीपस्य अग्रे भागे अन्तिमे भागे शङ्करः शम्भुः महादेवः स्थितः तत्र वर्तते, प्रोक्तः। प्राज्ञैः तस्य स्थानं तत्र प्रोक्तम् इत्यर्थः। हे दीपज्योतिः ते तुभ्यं नमः अस्तु, प्रणामः इति भावः अत्र विद्यते। अयञ्च अर्थः अत्र ध्वनितः वर्तते। दीपस्य मूलभागे नाम आरम्भभागः। वयं दीपज्वालनसमये सृष्टिस्थितिलयविचारे जानीमः। अस्माकं जीवने अपि आरम्भः अस्ति, मध्ये स्थितिः अस्ति, जीवनम् अस्ति, जीवनस्य अन्तमपि भवति इति प्रतिदिनम् एकं पाठं बोधयति दीपज्वालनकार्यम्। दीपं दृष्ट्वा, मूलभागं दृष्ट्वा आरम्भं स्मरामः, ब्रह्मणः स्थानम्। दीपस्य मध्यभागः स्थिरभागः अस्ति, तत्र विष्णुः स्थितिकारकः स्थितिकर्ता अस्ति, तस्य स्थानम्। दीपस्य अग्रभागः, दीपस्य ज्वाला यत्र वर्तते तत्र अत्यन्ततीक्ष्णा भवति दीपज्वाला। सः भागः शङ्करस्य रुद्रस्य भागः। यथा रुद्रः तीक्ष्णः वर्तते तथा रुद्रस्य भागः पुनश्च दीपस्य ज्वालनम् अन्तं भवति। तत्र अन्तिमः भागः अस्माकं जीवनमपि, जीवनस्य अन्तिमं भागं रुद्रसम्बद्धं शङ्करसम्बद्धं वर्तते इति पाठः दीपज्वालनावसरे वयं प्राप्नुमः। तादृशं पाठं वयं ज्ञातुं शक्नुमः। अतः एनं श्लोकं वदामः, यश्च अनुष्टुप् छन्दसि विद्यते। दीपमूले स्थितो ब्रह्मा दीपमध्ये जनार्दनः दीपाग्रे शङ्करः प्रोक्तो दीपज्योतिर्नमोऽस्तु ते। एनं श्लोकं कण्ठपाठं कृत्वा प्रतिदिनं दीपज्वालनसन्दर्भे गायन्तु। शुभमस्तु। धन्यवादः।